दशकं 59 वेणुगानं तद्बभुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्षकं मुमुरन्वदं श्रियः मन्मथोन्मदितमानसाक्रमाते तद्विलोकनर तत्सदस्तदः कोऽपिगादवनसेहिरे गरेगे काननो भगति मप्यहर्मुगे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसाम्बिकेक्षणा वेणुनादम् उपकर्ण्य दूरदः त्वद्विलास कलयाभिरेमिरे काननान्द मिलवान् भवानपि स्निग्धपाद पदले मनोरमे व्यत्यया कलित पादमास्थितः प्रत्यपूरयद मेणुनाळिकाम् मारभाडदुदगेजरीकुलम् निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामभिप्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं ताडसञ्चलित पादपल्लवं स्वत्विदं तव परोक्षमप्यको संविचिन्त्य मुहुरुर्वदाङ्गनाः निर्विषङ्गभवदङ्गदर्शिनीः केजरी गगमृगान्पशूनभि त्वत्पदप्रणयि काननं च ताः धन्यधन्यमिति नन्वमालयम् आभिवेयम् अदरामृतं कथा वेणुभुक्तरद शेषमेघदा दूरदो बद कृतं दुराचयेत् आकुला मुहुरिमासमामुखं प्रत्यगं च पुनरित्तमङ्गनाग चित्तयो निजरितादनुग्रहात् बद्धरागविवशा त्वयि प्रभो नित्यमापुरिग केत्यमोडदा रागस्तवज्जयते हि स्वभावान् मोक्षोपायो यत्र दर्श्यानवास्यते तासां केगं स्वद्वयं लब्धमासीति भाग्यं भाग्यम् पाहि मां मारुदेशं बर्हपीडं नडवरवभु कर्णयो कर्णिकारं बिभ्रद्वासः कनकगविषं वैजयन्तीं च माघां रन्ध्रान् वेणुम् अदरसुधया पूरयन् गोपवृन्दैः बृन्दारण्यो सगदरमणं प्राविशत् गेदकीर्तिः ॐ श्रीवेणुगोपालाय नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द